परमांगतिं प्रणवेन मृतं पूरयित्वा पालिकासु किञ्चित् प्रोक्ष्य जलमाशैव व्रीहिमुद्गसर्षपचनककुलुब्धा तिलमाशैव व्रीहिमुद्गसर्षपचनककुलुब्धा नोरुमाढगा प्रियङ्गुश्यामा कनीहारादिस्तदशद्वादशं भवन् गृहीत्वा या दादा ओषधित्किन वाक्येन कांस्यपात्रे धान्यानि मिश्रित्य क्षीरेण प्रक्षाल्य ओषधयो देवेभ्यः श्रेयकं पुरा वृन्दामि उभ्रूनामहं शतं धामानि सप्तदा शतं वा अम्बधामानि सहस्रमुत पौरुहः अथा शतक्रत्वो युजममे अधवदे प्रसूवदे फलिनीरफला उदा अश्वा इव सलिद्वरेर्वीर्धः पारयिष्णवः ओषधीरिति मातरस्तत्वो देवीर्वब्रुवेरपाकं सिविघ्नधीरिवरपश्चादयमानाः अश्वत्थेवो निशलं पर्णेव वसति कृता गोबाधयत्किलासथयत्सन्नवथ पूरुषं यदहं बाधयन्निमा ओषधीरो हस्त आदधे आत्मा यक्ष्मस्य न शिरिपुराजीवगृभो यथा गच्छन्ते राजानः समिधा विप्रस्स उच्यते भिषग्रक्षोहामी वदातनः निष्कचर्नाम वो यूयगुस्थसंकृतिः सरापदत्रिणीः स्तनयदामयति निष्कृता अन्यावो अन्यामवत्वन्यान्यस्या उपावता ताः सर्वा संविधाना इदं मे प्रापदावतः उच्छुष्मा ओषधीनां गावो गोष्ठादिवेरते दमगुं सनिष्यन्ति नामात्मानं तव पुरुषा स्वाहा परिष्ठा तेन इव व्रतमग्रमुः ओषधयः प्राजुत्यवर्यत्किञ्चिदनुभवं नृपः यास्थ आदस्थुरात्मानञ्या विविशः तास्ते यक्ष्मविवादन्तामुग्रामत्यमशीलिवा साकं यक्ष्मप्रभदश्येनेन कृति विना साकं वादस्य द्राज्या साकन्निहाकया अश्वावदेगुं समवदे मूर्धयन्ते मुदोदसं आवित्य सर्वा ओषधेरस्मा अरिष्टतादये या फलनीर्या अफला अपुष्पा याष्टपुष्पिणीः तानामुञ्चल्पगुं हसः या ओषधयः सोमराग्नि प्रविष्टा पृथिवी मनोतासान्त्वमस्युत्तमा प्रणोजीवातवेशवा अपपदन्तेरपदन्ति वा ओषधयः परे यञ्जीवमश्नवा महेन सरिष्याज पुरुषः याश्चेदमुपशृण्वन्ति याश्च दूरं परागता यः सङ्गत्यथा सर्वास्मै सन्दत्तभेषजं मावोर्षत्खनिता यस्मै चाहङ्खनामिव विपच्यदुष्पदस्माकं सर्वमस्त्वनातरम् ओषधयः सोमराग्नि प्रविष्टा पृथिवी मनो तासान्त्वमस्युत्तमा प्रणोजीवातमे ओषधयः सम्वदन्ते सोमेन सह राज्ञः करोति ब्राह्मणस्तगुं राजन् पारयामसि ब्रह्मजज्ञानं प्रजापतिनत्वनिदानमध्यं पालिकायां ब्रह्मजज्ञानं प्रथमं पुरस्तात् द्वितीयपदसृजावेन आवः सवधुन्यापमास्य विष्ठा सदश्चयो नमसदश्च विवः प्रजापतेन त्वदेदान्यन्यो विश्वादातानि परितापभवायत्कामास्ते जगमस्तन्नो सवजगुस्यामपदयोरीनां यदेन्द्रभयामहे स्वस्यदा विश्वस्पतिप्रतीच्यां यद इन्द्रभयामहे ततो नाभयं कृते मघवञ्चग्धितवदन्न उदय विद्विषा विमृधौजहि स्वस्तिदा विश्वस्पतिर्वृत्रः विमृधा वशीकृतेन्द्रः पुर एतन स्वस्तिदा अभयंकरः यमाय सोमं यमं यमेति दक्षिणस्यां यमाय सोमगं सुनिधयमाय जुहदावेः यमगं यज्ञागच्छद्यज्ञदूतो प्रजापतेन त्वदेदान्यन्यो विश्वादातानि प्रजापभूवात्कामास्ते यमं यमप्रस्तरमाहिसीदाङ्गिरभिः संविधानः आत्मा मन्त्राः विशस्तावहन्ते नाराजनः विषामादयस्वा यमं मे वर्ण तद्वायामिति प्रतीच्याम् इमं मे वर्णश्रुधे हवमद्याच मृडयात् वामवस्किराजके तद्वायामि ब्रह्मणा वन्दमानस्तदाचा तेजमानो हविर्भिः अहेडमाना वर्णे अभवद्गुरुशकं समान आयुः प्रमोदी कर्मो देवाग्मुख्येत स्वाहा त्रिशकं षट्को देवानावाहयामि स्थापयामि पूजयामि त्रिशकं देवता सहितान्यादिष्टिकपालकदेवताभ्यो नमो नमः षोडशोपचारपूजां कृत्वा पीठस्थितावायति देवी देवताभ्यो नमः गन्धं परिकल्पयामि नमः गन्धं परिकल्पयामि नमः आकाशतत्त्वात्मने पुष्पं परिकल्पयामि नमः वायुस्तत्त्वात्मने पुष्पं परिकल्पयामि नमः वायुस्तत्त्वात्मने दीपं दर्शयामि नमः तेजस्तत्त्वात्मने दीपं दर्शयामि नमः तत्त्वात्मने धूपं परिकल्पयामि नमः विश्वाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः कृष्णाय नमः मधुसूदनाय नमः विक्रमाय नमः वामनाय नमः श्रीराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकृष्णाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः रुद्राय नमः पुरुषोत्तमाय नमः नारसिंहाय नमः सुखिलाय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः धूपं वनस्पत्यद् भवेर्दिव्येन
तस्मादुपमाग्रापयामि साक्षात् दर्शयामि देवदेवानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यं दधाति माता महारानी की जय माता महारानी की जय जय Para sangkalpan perkara నామం అది నామం మాత్రం మధ్యలో మాత్రం ఉత్తరం చెప్పాలి. అలాగే మొన్న ఇవేగా ओम प्रथमतः असिताङ्गभैरवाय नमो नमः ध्यानं रक्त्वाज्वलज्जटाधरं शिशितो रक्ताङ्गतेजोमयो अस्ते शूलकपालपाषाणमर्गो लोकस्य रक्षारकं निर्वाणं शरवाहनं त्रयनं सोमानलोलाहलं वन्दे भूतविशाजनाथमकटं क्षेत्रस्य बालं शिवम् असिताङ्गभैरवाय नमो नमः ध्यायामि ओम भट्टविस्वः असिताङ्गभैरवमावाहयामि स्थापयामि पूजयामि असिताङ्गभैरवमावाहयामि स्थापयामि पूजयामि रुरुभैरवदेवताभ्यो नमो नमः रुरुभैरवाय नमो नमः उद्यद्भास्करभं त्रिजनं रक्तवाजां भजानं तस्माच्छवरदं कपालमभयो शोलं दधानाङ्गरे नीलग्रीवदमुहरं भूषणान्तं शन्ते अशमध्वजो बन्धुकारानवाजास्ति भयं देवतां सभाभैरवो क्रोधभैरवे गच्छ क्रोधभैरवमावाहयामि शित्यर्थं मम निर्वहित पीठ स्थलानां सकलविध नरघोष दिष्टिदोष दृष्टिदोष शत्रुघोष परयंत्र परमंत्र परतंत्र विषचूलिका प्रयोग विच्छिन्नता शित्यर्थं देवी अनुग्रह शित्यर्थं मम मनस्संकल्पित मास दीक्षा प्रभृति मम पीठ दिन दिन अभिवृद्धि शित्यर्थं जन आकर्षण जन मैत्रीकरण सिद्ध्यर्थं मम पीठ राजद्वारे राजमुखे सर्वदा सर्वकार्येषु दिग्विजयता शित्यर्थं सकलविध ऋणबाध निवारण शित्यर्थं त्रिशक्ति याग यागशाला प्रवेश अनंतरे यथाशक्ति साक्षी पूर्वक अखंड दीप आराधनु करिष्ये नीलुवल पेट्टुकोंडయ్య नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकंठाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः चालंడి ज्योतिष्कृतं त्वा साधयामि ज्योतिर्विदं त्वा साधयामि भास्वतीं त्वा साधयामि ज्वलन्तीं त्वा साधयामि मल्मला दीप्यमानान् त्वा साधयामि रोचमानान् त्वा साधयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि वाहनं समर्पयामि नवरत्नखचितं स्थापितं सिंहासनार्थे अक्षदान् समर्पयामि ఇక్కడ చూడి పక్క
आभरणार्थे पुष्पाणि समर्पयामि पुष्पाक्षतैः भवाय देवाय नमः शर्वाय देवाय नमः ईशानाय देवाय नमः पुष्पतेर्देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः भवस्य देवस्य पत्न्यै नमः शर्वस्य देवस्य पत्न्यै नमः ईशानस्य देवस्य पत्न्यै नमः पुष्पतेर्देवस्य पत्न्यै नमः रुद्रस्य देवस्य पत्न्यै नमः उग्रस्य देवस्य पत्न्यै नमः भीमस्य देवस्य पत्न्यै नमः महतो देवस्य पत्न्यै नमः बल्ला निवेदयामि प्रोक्ष्या प्रशिक्ष्य तत्सर्वमगजवसेर्मध्येन तत्क्षालनसन्निवदाभ्यो नमः चलबला निवेदयामि अमृतमस्तु अमृतावस्तर्णमसि ओम प्राणाय स्वाहा आम उपानाय स्वाहा आम ज्ञानाय स्वाहा आम दानाय स्वाहा आम समानाय स्वाहा आम मध्ये मध्ये पानीयं समर्पयामि अमृताभिधानमसि उत्तापरसं समर्पयामि हस्तौ पादौ प्रक्षालयामि शुद्ध आचमनीयं समर्पयामि वल्लिरनक्षत्रवेण्णि पुगीफलस्य कर्पूरेर्नागवल्लिदले युतं मुक्ता चूर्णसमायुक्तं ताम्बूलं प्रजोक्ष्यतां रक्षासूत्रदिष्टान देवताभ्यो नमो नमः ताम्बूलार्धं पुष्पाणि समर्पयामि सम्राजं जागे ओम सम्राजं मंगलानि भवन्तु नित्यशिरस्तु नित्यसन्मंगलानि भवन्तु कर्पूराणि मंगलद्रव्याणि राजेन्द्रश्याम नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि रक्षान्धारयामि नमस्करोमि प्रथमवारे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरुनक्षत्रदिग्भागे श्रीशैलस्कीजाति प्रदेशे कृष्णा गोदावरी मध्यप्रदेशे रमन्तरेवता गोब्राह्मण हरिहर गुरुचरण सन्निधौ श्रीराजश्यामलामेन वाराही रेवके समेत ललिता परमेश्वरी रेवकी ह्रीपीठ सन्निधौ अस्मिन् वर्तमान व्यावहारिकदात्रमानेन श्री पराभवन ब्रह्मत्सरे उत्तराग्ने ग्रीष्मऋतौ ज्येष्ठमासे शुक्लपक्षे भारतकादिनौ भृगुवासरे विशाखा नक्षत्रे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुण विशेष विशिष्टागां शुभधरौ श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं प्रदोष काल काल भैरव स्वामी देवता उद्दिश्य काल भैरव स्वामी देवता प्रीत्यर्थं अभिषेक प्रकरणं करिष्ये औपचारिक स्नानम् आपोहिष्ठामयोभवस्थान ऊर्जेतधातना महेरणाय दीक्षते योश्वतमोरसस्तस्य भाजयते हनः सतीर्भमादरः तस्मा अरङ्गमामभोजस्य क्षुयाजिन्मथा आपो जनकभाजनः शुद्धोदक स्नानं समर्पयामि स्नानानन्तरं దీంట్లో ఉన్న సుగంధ ద్రవ్యాలు నీళ్ళు సాంబార్ వస్తుంది क्षीराभिषेक सहित विशेष मधुरसाभिषेकं करिष्ये शिवं बभूवने हनः यादे रुद्रशिवातनो रखा रामावतारिणी या विजङ्गिरिजं हस्ते विभर्ष्यस्तमे गिरित्रदाङ्कुरमाहिकं से पुरजगदो शिवेन वददात्मागिरिशाच्छा वदामसि सर्वमिज्जगदयक्ष्मकं समना असतो जवादजमन्ता प्रथमो दैत्याभिषगो सर्वान् जम्भयन् सर्वाश्चयादधान्यः अनागस्ताम्रो अरुणवदमप्रस्तमङ्गलः देवानुं रुद्राभिजादिक्षश्रिता सहस्रगो वै शाकुं हेडैमहे असत्यो सर्पजनीलग्रीवो विलोहितः जन्नतहार्यः विश्वाभूतानि तस्ये महाभुरस्य निषङ्गते त्रिमीढमहस्ते बभूवते धनः अस्मात् विश्वरस्तमयक्ष्मगापरभुजा सुदाय धृष्णवे अभ्यामुदले नमो बाहुभ्यां तव धन्मने धन्मनो हैतरस्मान् वृणन्ति विश्वतः आकेशरस्तवारे अस्मन्निधेहिनो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुराम्बकाय त्रिकाग्निकालाय कालातीताय वेदान्ताय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो शान्तमलये नमो नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनां मलये नमो नमः सुस्मिन्दराय नमो नमः बभ्रशाय व्याधिनेन्द्राणां पदये नमो नमः कृष्णानां मलये नमो नमः भवस्ये केतनां मलये नमो नमः क्षेत्राणां मलये नमो नमः सोदागाहं याजमनानां मलये नमो नमः वृक्षाणां पदये नमो नमः मन्त्रिणे वारजाय वृक्षाणां पदये नमो नमः भवन्तये वारिवस्कुताय औषधीनां पदये नमो नमः भोलाय कृष्णे मन्त्रीणां पदये नमो नमः कृष्णवीतादिधामदे पदये नमः नमः सहमानागिनिव्याधिनां व्याधिनीनां पदये नमो नमः प्रभुभाय सेनानां पदये नमो नमः पदये नमो नमः उच्चेतने पदये नमो नमः
नमो नमः आनन्दानेभ्यः प्रतिधारेभ्यः नमो नमः आयच्छद्भ्यावदेभ्यः नमो नमः विद्याभ्यः नमो नमः आदिरेभ्यः यारेभ्यः नमो नमः समभ्यः जाङ्कृभ्यः नमो नमः सिद्धभ्यः नमो नमः सभाभ्यः सभापतिभ्यः नमो नमः श्रेयभ्यः सभापतिभ्यः नमो नमः शतधन्वने जन्मा गिरिजाय विनिष्ठाय जन्मा मेघर्जमाय देशमने जन्मा भस्माय जमावनाय जन्मा भादय वर्षेय जन्मा वृद्धाय समृद्धवने जन्मा अग्रयाय प्रधानाय जन्मा आगवेदादिराय जन्मा शेखराय लयभ्याय जन्मा ऊर्जाय जन्मा संज्ञाय जन्मा स्वादस्याय द्वीप्याय जन्माध्याय जन्मा पूर्वदाय जन्मा मध्यमाय जन्मा हत्याय भद्रकाय जन्मा स्वाध्याय प्रधर्याय जन्मा ज्ञान्याय जन्माय जन्मा वर्याय जन्मा स्वोत्राय पमान्याय जन्मा अन्याय जगक्षाय जन्मा सभाय प्रदेशवाय नमोऽस्तुभ्याय दारण्याय धर्मो दस्मवे प्रमदाय धर्मो दूताय प्रेताय धर्मो रंगिने देशमते धर्मस्ति क्षेलवेदाय धने धर्मस्वाम सुधन्मने धर्मस्तुत्याय दमध्याय धर्मकाट्याय दनीप्याय धर्मस्तुत्याय धरस्याय धर्मादात्याय दवेशुदाय दा नमः पूज्याय दावत्याय धर्मावत्याय दावत्याय धर्मामेध्याय विद्युत्याय धर्म इंद्रियाय दावत्याय धर्म वात्याय धर्मेन्द्रियाय धर्म वास्तव्याय वास्तवाय दा नमस्काराय रुद्राय नमस्ताम्राय दारुणाय नमस्तेंगाय नमोदय नमः उग्राय भीमाय नमः ग्रेवधाय दूरेवधाय नमः अन्ते दहनि यथे नमः वृक्षे द्वारके नमस्ताराय नमः शंभवे नमः भवे नमः शंकराय नमः ज्ञान समदं देवजय दशपदे दशम संग्रामे अस्मिन् नादरो यच्छन्तय चमनराज्य विदादश्यामतवरुद्रप्रीडो आनामधे पदरमादमादरं प्रियामानस्तनवारुदरीर्णः यान्मना सभाविदावधे स्मृतात्मसादेवते साधनादेव ब्रोकिदाजन शर्म एतद्विप्रः वद्यं लद्वान्यन्ते अस्मन्नव भक्तसेना अवस्थिरामर्हद्यन्तरस्वमेन सोतायतनयायुर्याय रमे वृक्षाय धनिजाय गुरुजन्मदानादृग्नाकं याते धातुं मेध्यस्मन्नव भक्तदा दादा निजाना भगव पराधीनां साधुधे तेजारुन्दः त्रियाजनेव दन्तार दत्तदे इरग्रीवासरिगण्ठा सर्वाजाक्षमाजनाः ये वृक्षान् तस्मिन् नीलग्रीवाविलाहिताः ये अन्ये विद्यन्ते भाद्रे जुहोदाजनान् ये तीर्थानि पर्यन्तशकावन्तान् शङ्किनः यज्ञस्य मायया सर्वानवययामहे उच्चरे स्वाहा उच्चरे स्वाहा प्राणानां ग्रन्थिरतिरुद्रोवाहिषां तेनां व्यायन्त्वा नमोऽस्तुते विष्णवे मृत्युर्मे वाहि ओम काल भैरवाय नमः कालकालाय नमः कालकालाय नमः कालात्मकाय नमः कालात्मकाय नमः काममन्त्रज्ञे नमः काशीपुरनायकाय नमः करुणावारधन्ये नमः कामदावजाय नमः कादन्ये नमः करजाय नमः कुकुरजाय नमः कपालन्ये नमः कालजेश्वराय नमः कालकण्ठाय नमः कराक्षग्रहाय नमः
कपालराय नमः कव्याय नमः कालविधाय नमः कालिमाताय नमः कालमुदाय नमः कालाध्यक्षाय नमः कालविद्याय नमः गजरेश्वराय नमः कालाध्यापराजनाय नमः रक्ताञ्जनाय नमः कालकुठाय नमः करण्य नमः कमनीयाय नमः कोणरेक्षण्ये नमः गन्धरेश्वराय नमः महेन्द्राय नमः मुन्ये नमः कामनन्दराय नमः महानेनाय नमः कामरूपज्ञे नमः कंठस्थाय नमः क्रियारूपाय नमः कदमनाय नमः इंद्रेन्द्राय नमः गौन्ये नमः कालराजाय नमः क्रियाप्रदाय नमः गणाज्ञे नमः कपराय नमः गुरुवे नमः कालात्मकाय नमः गणाधिराय नमः जयेन्द्राय नमः कामगोष्ठाय नमः कालकण्ठराजाय नमः कमलब्धाय नमः जयेन्द्राय नमः दारकाय नमः कमलाक्षण्ये नमः कृतरूपाय नमः जयेन्द्राय नमः कामधेनाय नमः कामधेनाय नमः कमलेक्षण्ये नमः जयेन्द्राय नमः कालनीताय नमः कदम्भाद्रिण्ये नमः कामाख्यन्द्राय नमः कालभैरवाय नमः कुण्डलीप्राय नमः क्रियाच्छलत्रिण्ये नमः कामधेन्द्रे नमः कामोषणे नमः कार्यकार पत्रपुष्पाक्षर पूजां समर्पयामि इति अष्टोत्तरसहस्रनाम पूजां समर्पयामि ఆయన కూడా లేదు నేను ఫస్ట్ టైం చదువుతా చెప్పు మొదలుపెట్టా కంపాయమానం సం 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 సారమూర్తిం శరమగుణజటాశేఖరం చంద్రబింబా దం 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 దీర్ఘకాయం వికృతినకముఖచ్చోత్థరోమంకరాళం తం పం పం పాపనాశం ప్రణమత సతతం భైరవం క్షేత్రవాలో చెప్పు రం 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 రక్తవర్ణం కటతకటనం విక్షదంష్ట్రాకరాళం ఘం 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 ఘోష ఘోషం గగ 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 గం పూర్ణతేజం మం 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 యం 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 భూతనాథం కిలి కిలి కిలితం బాలకేలి ప్రధానం అం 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 అంతరిక్షం ప్రణమత సతతం భైరవం క్షేత్రవారో ఖం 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 అగ్రహేయం విషయోదం మయం కాలకాలం ఖం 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 హర హర హరం తక్త సందిప్యమానం హం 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 అహంకారనాదం ప్రకటిత గహనం గర్జిదేర్భోగకంబో వం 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 బాలలేనం ప్రణమత సతతం భైరవం క్షేత్రవారో సం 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 సంహారమూర్తిం వం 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 క్షరూపం భం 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 రక్తవర్ణో ఐం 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 క్షరూపం రౌం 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 రుద్రరూపం నం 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 రక్తవర్ణో భూం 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 రవర్ణో ఓం నమో భగవతే కాలభైరవ స్వామి దేవతాభ్యో నమో నమః ధూపమాగ్రాపయామి శివ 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 భైరవ భైరవ శివ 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 భైరవ భైరవ శివ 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 భైరవ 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 బం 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 భైరవ భైరవ బం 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 భైరవ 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 బం బం శివ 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 భైరవ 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 ఓహో ఆహా ఓహో ఈ ఓహో భైరవ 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 నమ పార్వతీ
శివాజీ హర హర మహా